ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಕಿಂ ವಾನೇನ ಧನೇನ ವಾಜಿಕರಿಭಿಃ ಪ್ರಾಪ್ತೇನ ರಾಜ್ಯೇನ ಕಿಂ ವಾ ಪುತ್ರಕಲತ್ರ ಮಿತ್ರ ಪಶುಭಿಃ ದೇಹೇನ ಗೇಹೇನ ಕಿಂ ಜ್ಞಾತ್ವೈತತ್ ಕ್ಷಣಭಂಗುರಂ ಸಪದಿರೇ ತ್ಯಾಜ್ಯಂ ಮನೋ ದೂರತಃ ಸ್ವಾತ್ಮಾರ್ಥಂ ಗುರುವಾಕ್ಯತೋ ಭಜ ಭಜ ಶ್ರೀ ಪಾರ್ವತಿ ವಲ್ಲಭಂ. एतस्य श्लोकस्य पदच्छेदं पश्यामः. किं वा अनेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किं वा पुत्रकलत्रमित्रपशुभिः देहेन गेहेन किं ज्ञात्वा एतत् क्षणभंगुरं सपदि रे त्याज्यं मनः दूरतः स्वात्मार्थं स्व आत्मा अर्थं गुरुवाक्यतः भज भज श्री पार्वती वल्लभम्. इदानीम् एतस्य श्लोकस्य अर्थानुगुणम् अन्वयं जानीमः. अनेन धनेन वाजिकरिभिः किं वा प्राप्तेन राज्येन किं वा पुत्रकलत्रमित्रपशुभिः किं देहेन गेहेन किं रे एतत् क्षणभंगुरं ज्ञात्वा सपदि मनः दूरतः त्याज्यं स्वात्मार्थं गुरुवाक्यतः भज भज श्री पार्वती वल्लभम्. अस्मिन् श्लोके परमेश्वरस्य जगदीश्वरस्य प्रार्थना कृता वर्तते. अत्र कश्चन बोधन विचारः विद्यते. स्वात्मार्थं गुरुवाक्यं स्वीकृत्य गुरोः वचनम् आज्ञां स्वीकृत्य पार्वती वल्लभं भज भज इति अत्र विवरणं कृतं विद्यते. कथम् इत्युक्ते अस्माभिः एतत् सर्वं ज्ञातव्यं. किमिति अनेन धनेन वाजिकरिभिः किम् अस्माकं जीवनं किं भवेत्. अनेन एतेन धनेन वित्तेन वाजिकरिभिः, वाजि अश्व, करि गज, अश्वैः गजैः किं प्रयोजनं. पुनश्च राज्येन प्राप्तेन राज्येन किं समस्तं राज्यं प्राप्तमस्ति, समस्तं अस्ति, अस्माकं समीपे सर्वमपि अस्ति, तेन किं प्रयोजनं. पुनश्च पुत्रकलत्रमित्रपशुभिः किम् अस्माकं समीपे पुत्राः सन्ति, कलत्रमस्ति, मित्राणि सन्ति, पशवः अपि सन्ति, एवं समृद्धम् अस्ति अस्माकं कुटुम्बं, तथापि तेन किं प्रयोजनम्. एतेन देहेन शरीरेण किं गेहेन गृहेण किं प्रयोजनम्. अतः रे एतत् सर्वं क्षणभंगुरं यत्किमपि दृश्यते तत् क्षणेन नष्टं भवति. वयं सर्वे मायाजाले स्मः. एतत् सर्वमपि एकेन क्षणेन नष्टं भवति. पुत्रकलत्रमित्रादयः शरीरं गृहं अश्वगजादयः राज्यं सर्वम् अपि एकस्मिन् क्षणे विनष्टं भवति. एतत् सर्वं गुरुवाक्यतः ज्ञातव्यं.
गुरोः उपदेशात् सर्वं ज्ञातव्यम्। एतत् सर्वं ज्ञात्वा मनः दूरतः एतत् सर्वं त्याज्यं भवेत्। एतेषु मनः न गच्छेत् तथा अस्माभिः व्यवहर्तव्यम्। एतेषाम् उपरि यदि अस्माकं मनः लग्नं भवति तदा वयं बहिः आगन्तुं न शक्नुमः। अतः गुरोः सेवां कृत्वा एतत् सर्वं ज्ञात्वा गुरोः वाक्यतः आत्मनः उद्धारार्थं आत्मार्थं स्वात्मार्थं गुरुबोधनं गुरोः वचनं स्वीकृत्य पार्वती वल्लभं भज भज भो मूढ भज भज गोविन्दम् इति यथा शङ्कराचार्यैः उक्तं तथैव अत्र श्री पार्वती वल्लभं त्वं भज तेन विना कोऽपि नास्ति, भवतः उद्धारार्थम् आत्मोद्धारार्थं कोऽपि नास्ति, अतः पार्वती वल्लभं भज भज इति उपदेशरूपेण अयं श्लोकः रचितः। अयं श्लोकः शार्दूलविक्रीडितम् इति छन्दसि रचितः विद्यते। एकवारं गायाम। किं वानेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किं वा पुत्रकलत्रमित्रपशुभिर्देहेन गेहेन किम् ज्ञात्वैतत् क्षणभङ्गुरं सपदि त्याज्यं मनो दूरतः स्वात्मार्थं गुरुवाक्यतो भज भज श्रीपार्वती वल्लभम्। अस्य श्लोकस्य अभ्यासं कुर्वन्तु। पुनरेकम् एतादृशं श्लोकं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु। धन्यवादः।